महाकाली महालक्ष्मी महादेवी सरस्वती। त्रिपुरा श्यामला बाला श्रीमाता शरणं मम। मत्स्यकूर्मवराहध्यै अवतारैर्मनोहरैः गोप्ता सर्वस्य लोकस्य वैकुण्ठः शरणं मम। आदिवारं तेजसामसि तेजस्वी त्रयीमूर्ति दिवाकरः। पद्मबन्धुः सह प्रांसुः आदित्यः शरणं मम। सोमवारं गङ्गायाः सैकते दिव्ये पार्वत्या सहितो गुरुः। गणेशस्कन्दसंयुक्तः शिवो रक्षतु सर्वदा। मङ्गलवारं मर्कटेश महोत्साह लङ्कादहनपण्डिता सीतारामप्रियस्वामिन् मारुते शरणं भवान्। बुधवारं महावीरं जगत्पूज्यं शिवविष्णुं तनूभवं भक्तकल्पद्रुमं देवं शास्तारं प्रणमाम्यहम्। गुरुवारं देवस्वरूपं तं भक्तानामिष्टदायकं सर्वज्ञं सर्वसुलभं सायिनाथं नमाम्यहम्। शुक्रवारं सर्वभूतहिते देवी सर्वसम्पत्प्रदायिनी पद्ममालाधरे देवी नारायणी नमोऽस्तु ते। शनिवारं शेषाचलसमावास भक्तानामभयप्रदा वासुदेवरमाकान्त वेङ्कटेश नमोऽस्तु ते। आदिदेव नमस्तुभ्यं प्रसीद मम भास्कर। दिवाकर नमस्तुभ्यं प्रभाकर नमोऽस्तु ते। एहि सूर्यसहस्रांशो तेजोरासे जगत्पते। अनुकम्पय मां प्रीत्या गृहाणार्घ्यं दिवाकर। नमः सवित्रे जगदेकचक्षुषे जगत्प्रसूतिस्थितिनाशहेतवे। त्रयीमयाय त्रिगुणात्मधारिणे विरिञ्चि नारायण शङ्करात्मने। ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं। रावणं च अग्रतो दृष्ट्वा युद्धाय समुपस्थितं। दैवदैच्छः समागम्य द्रष्टुमभ्यागतो रणम् उपागम्य ब्रवीद्रामं अगस्त्यो भगवान् ऋषिः। राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वानरीन् वत्स समरे विजयिष्यसि। आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यं अक्षयं परमं शिवं। सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनं आयुर्वर्धनमुत्तमं। रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरम्। सर्वदेवात्मको ह्येष तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गवस्तिः। एष ब्रह्मश्च विष्णुश्च शिवः स्कन्दप्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यपाम्पतिः। पितरो वसवः साध्या यस्विनो मरुतो मनुः वायुर्वह्निः प्रजा प्राणः ऋतुकर्ता प्रभाकरः। आदित्यः सविता सूर्यः खगः पुषा गवस्तिमान् सुवर्णसदृशो भानुः हिरण्यरेता दिवाकरः। हरिदस्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरोन्मदनः शम्भुः त्वष्टा मार्ताण्डकोंसुमान्। हिरण्यगर्भः शिशिरः तपनो भास्करो रविः अग्निगर्भोदितेः पुत्रः शङ्खः शिशिरन्नाशनः। व्योमनाथस्तमो भेदी ऋग्यजुस्सामपारगः घनावृष्टिरपामित्रः विन्ध्यवीधिप्लवङ्गमः। आतपी मण्डली मृत्युः पिङ्गळः सर्वतापनः कविर्विश्वो महातेज रक्तः सर्वभवोद्भवः। नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मा नमोऽस्तु ते। नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमो नमः। जयाय जयभद्राय हर्यस्वाय नमो नमः। नमो नमः सहस्रांसो आदित्याय नमो नमः। नम उग्राय वीराय सारंगाय नमो नमः। नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः। ब्रह्मेशानाच्युतेशाय सूर्य आदित्य वक्षसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः। तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः। तप्तचामीकराभाय वह्नये विश्वकर्मणे नमस्तमोऽभिनिघ्नाय रवये लोकसाक्षिणे। नाशयत्येष वैभूतं तदेव सृजति प्रभुः पायत्येष तपत्येष वर्षत्येष। एषा गभस्तिभिः। एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः। एष एवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां। वेदाच्च क्रतवच्चैव क्रतूनां फलमेव च। यानि कृत्यानि लोकेषु सर्व एष रविप्रभुः। येन मापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चित् नावसीदति राघव। पूजयस्वैनमेकाग्रह देवदेवं जगत्पतिम् एतत्त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि। अस्मिन् क्षणे महाबाहो रावणं त्वं वदिष्यसि। एवमुक्त्वा तदागस्त्यो जगाम च यथागतम्। एतच्छ्रुत्वा महातेजः नष्टशोको भवत्तदा धारयामास सुप्रीतः राघवः प्रयतात्मवान्। आदित्यं प्रेक्ष्य जप्त्वा तु परं हर्षमवाप्तवान्। त्रिराचम्या शुचिर्भूत्वा धनुरादाय वीर्यवान्। रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत्। सर्वयत्नेन महता वधे तस्य धृतो भवत्। अध रविरवदन्निरीक्ष्य रामं मुदितामनाः परमं प्रहृष्यमाणः। निशिचरपति संक्षयं विदित्वा सुरगण मध्यगतो वचस्त्वरेति। आदिदेव नमस्तुभ्यं प्रसीद मम भास्कर। दिवाकर नमस्तुभ्यं प्रभाकर नमोऽस्तु ते। सप्ताश्वरथमारूढं प्रचण्डं कश्यपात्मजं श्वेतपद्मधरं देवं तं सूर्यं प्रणमाम्यहम्। लोहितं रथमारूढं सर्वलोकपितामहं महापापहरं देवं तं सूर्यं प्रणमाम्यहम्। त्रैगुण्यं च महासूरं ब्रह्मविष्णुमहेश्वरं महापापहरं देवं तं सूर्यं प्रणमाम्यहम्। बृंहितं तेजसां पुञ्जं वायुराकाशमेव च प्रभुस्त्वं सर्वलोकानां तं सूर्यं प्रणमाम्यहम्। बन्धूकपुष्पसङ्काशं हारकुण्डलभूषितं एकचक्रधरं देवं तं सूर्यं प्रणमाम्यहम्। तं सूर्यं लोककर्तारं महातेजः प्रदीपनं महापापहरं देवं तं सूर्यं प्रणमाम्यहम्। श्रीविष्णुं जगतां नाथं ज्ञानविज्ञानमोक्षदं महापापहरं देवं तं सूर्यं प्रणमाम्यहम्। सूर्याष्टकं पठेन्नित्यं ग्रहपीडप्रणाशनम् अपुत्रो लभते पुत्रं दरिद्रो धनवान् भवेत्। अमिषं मधुपानं च यः करोति रवेर्धिने सप्तजन्म भवेद्रोगी जन्म जन्म दरिद्रता। स्त्रीतैलमधुमांसानि ये त्यजन्ति रवेर्धिने न व्याधिशोक दारिद्र्यं सूर्यलोकं स गच्छति। शेषाचलसमावास भक्तानामभयप्रदा वासुदेव रमाकान्त वेङ्कटेश नमोऽस्तु ते। श्रीवेङ्कटाचलाधीशं श्रियाध्यासितवक्षसं श्रितचेतनमन्दारं श्रीनिवासमहं भजे। श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिना श्रीवेङ्कटनिवासाय श्रीनिवासाय ते नमः। नमः श्रीवेङ्कटेशाय नमो ब्रह्मोदराय च नमो नाथाय कान्ताय रमाया पतये नमः। नमः शान्ताय कृष्णाय नमस्ते धृतकर्मणे अप्राकृतशरीराय श्रीनिवासाय ते नमः। अनन्तमूर्तये नित्यमनन्तशिरसे नमः। अनन्तबाहवे श्रीमन् अनन्ताय नमो नमः। सरीसृपगिरीशाय परब्रह्मान् नमो नमः। श्रीनारायणकवचम्। राजोवाच यया गुप्तः सहस्राक्षः सवाहान् रिपुसैनिकान् क्रीडिन्निव विनिश्चित्य त्रिलोक्या बभुजे श्रियं भगवंस्तन्ममाख्याहि वर्म नारायणात्मकम् यथा ततायिनः शत्रून् येन गुप्तो जयन्मृधे। श्रीशुक उवाच वृतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुपृच्छते नारायणाख्यं वर्माह तदिहैकमनः शृणु। श्रीविश्वरूप उवाच धौताङ्घ्रिपाणिराचम्य सपवित्रौदङ्मुखः कृतस्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः नारायणमयं वर्म सन्नह्येद्भयागते दैवभूतात्मकर्मभ्यो नारायणमयः पुमान् पादयो जानुनोरुर्वोरुदरे हृद्यथोरसि मुखे शिरस्यानुपूर्व्यादोङ्कारादीनि विन्यसेत्। नमो नारायणायेति विपर्ययमथापि वा करन्यासं ततः कुर्याद्वादशाक्षरविद्यया प्रणवादियकारान्तमङ्गुल्यं गुष्ठपर्वसु न्यसेद्धृदय ओङ्कारं विकारमनुमोधनी शकारं तु भ्रुवोर्मध्ये। विसर्गं भडन्तं तत्सर्वदिक्षु विनिर्दिशेत्। ॐ विष्णवे नम इति। आत्मानं परमां ध्याये ध्येयं षट्शक्तिभिर्युतम्। विद्या तेजस्तपोमूर्तिमिमं मन्त्रमुदाहरेत्। ॐ हरिर्विदध्यान्मम सर्वरक्षां न्यस्ताङ्घ्रिपद्मपतगेन्द्रपृष्ठे दरारिचर्मासि गदेषु चापपासान् दधानोष्टगुणोष्टबाहुः। जलेषु मां रक्षतु मत्स्यमूर्तिर्यादो गणेभ्यो वरुणस्य पासात्। स्थलेषु मायावटुवामनो व्यात्रिविक्रम खेवतु विश्वरूपः। दुर्गेष्वटव्याजिमुखादिषु प्रभु पायान् नृसिंहो सुरयूथपारिः। विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुन्यपतंश्च गर्भाः। रक्षत्वसो माध्वनियज्ञकल्प स्वदंश्रयोन्नीतधरो वराहः। रामो त्रिकोटेष्वथ विप्रवासे स लक्ष्मणो व्याध्वरताग्रजोऽस्मान्। मामुग्रधर्मादखिलात् प्रमादान्नारायण पातु नरश्च हासात्। दत्तस्त्वयोगादथ योगनाथ पायाद्गुणेश कपिल कर्मबन्धात्। सनत्कुमारोऽवतु कामदेवाधयाननु मां पथि देवहेलनात्। देवशिवर्य पुरुषाच्चनान्तरात् कूर्मो हरिर्मां निरयादशेषात्। धन्वन्तरिर्भगवान् पात्वपथ्याद्वन्द्वाद्भयादृषभो निश्चितात्मा। यज्ञश्च लोकादवताच्चनान्ताद्बलो गणात् क्रोधवसादहीन्द्रः। द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणात् प्रमादात्। कल्किः कलिः कालमलात् प्रपातु धर्मावनायोरुकृतावतारः। मां केशवो गदया प्रातरव्यात् गोविन्द आसङ्गवमात्तवेणुः। नारायणः प्राह्ण उदात्तशक्तेर्मध्यन्दिने विष्णुररीन्द्रपाणिः। देवो पराह्णे मधुहोग्रधन्वा सायं त्रिधामावतु माधवो मां। दोषे हृषे केशवुदाथ रात्रे निषेध एकोऽवतु पद्मनाभः। श्रीवत्सधाम पररात्र ईश प्रत्यूष ईशोऽसिधरो जनार्दनः। दामोदरो व्यादनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः। चक्रं युगान्तानलतिग्मनेमि भ्रमत् समन्ताद्भगवत्प्रयुक्तम्। दन्दग्धिदं दग्ध्यरिसैन्यमासु कक्षं यथा वातसखो हुताशः। गदेशनिस्पर्शनविस्फुलिङ्गे निष्पिण्ढे निष्पिण्ढ्यजितप्रियासे। कूष्माण्डवैनायकयक्षरक्षो भूतग्रहांश्चूर्णय चूर्णयारीन्। त्वं यातु धानप्रमथ प्रेतमातृपिशाच विप्रग्रहघोरदृष्टीन्। दरेन्द्रविद्रावय कृष्णपूरितो भीमस्वनोरे हृदयानि कम्पयन्। त्वं तिग्मधारा शिवरारि सैन्यमीश प्रयुक्तो मम छिन्धि छिन्धि। चक्षुंषि चर्मन् शतचन्द्रछादय द्विषामघोनां हर पापचक्षुषा। यन्नो भयं ग्रहेभ्यो भूतकेतुभ्यो नृभ्य एव च। सरीसृपेभ्यो दंष्ट्रिभ्यो भूतेभ्यो होभ्य एव वा। वस्तुतः सदसच्च यत् सत्येनानेन नः सर्वे यान्तु नाशमुपद्रवाः। यथैकात्म्यानुभावानां विकल्परहितः स्वयं भूषणायुधलिङ्गाख्या धत्ते शक्तिः स्वमायया। तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगः। विदिक्षु दिक्षूर्ध्वमध समन्तादन्तर्बहिर्भगवान् नारसिंहः प्रहापयं लोकभयं स्वनेन स्वतेजसा ग्रस्तसमस्ततेजाः। मघवन्निदमाख्यातं वर्म नारायणात्मकं विजेष्यस्यञ्जसायेन दंसितोऽसुरयोधपान्। एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा पदावासं स्पृशेत् सत्यः साध्वसात् स विमुच्यते। न कुतश्चित् भयं तस्य विद्यां धारयतो भवेत्। राजदस्युग्रहादिभ्यो व्याध्यादिभ्यश्च कर्हिचित् इमां विद्यां पुरा कश्चित् कौशिको धारयन् द्विजः। योगधारणया स्वाङ्गं जहौ समरुधन्वनि तस्योपरि विमानेन गन्धर्वपतिरेकदा ययौ चित्ररथस्त्रीभिर्वृतो यत्र द्विजक्षयः। गगनान्यपतत् सत्यः सविमानो ह्यवाक्षिराः सवालखिल्यवचनादस्थीन्यादाय विस्मितः। प्रास्य प्राची सरस्वत्यां स्नात्वा धाम स्वमन्वगात्। श्रीशुक उवाच य इदं शृणुयात् काले यो धारयति चाधृतः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात्। एतां विद्यामधिगतो विश्वरूपाच्छतक्रतुः त्रैलोक्यलक्ष्मीं बभुजे विनिश्चित्य मृधे सुरान्। इति श्रीमद्भागवते महापुराणे षष्ठस्कन्धे नारायणवर्मोपदेशो नामाष्टमोऽध्यायः। ब्रह्मोवाच नमस्येयन्मयं सर्वमेतत्सर्वमयश्च यः विश्वमूर्ति परं ज्योतिर्यत्तध्यायन्ति योगिनः। यरुज्मयो यो यजुषां निधानं साम्नां च यो यो निरञ्चिन्त्य शक्तिः त्रयीमयः स्थूलदयार्धमात्रा परस्वरूपो गुणपारयोग्यः। त्वां सर्वहेतुं परमं च वेद्यमाद्यं परं ज्योतिरवेद्यरूपं स्थूलं च देवात्मतया नमस्ते भास्वन्तमाद्यं परमं परेभ्यः। सृष्टिं करोमि यदहं तव शक्तिराध्या तत्प्रेरितो जलमही पवनाग्निरूपां तद्देवतादिविषयां प्रणवाध्यशेषां नात्मेच्छया स्थितिलयावपि तद्वदेव। वह्निस्त्वमेव जलशोषणतः पृथिव्याः सृष्टिं करोषि जगतां च तदाध्यपाकम्। व्यापी त्वमेव भगवन् गगनस्वरूपम् त्वं पञ्चधा जगदिदं परिपासि विश्वम्। यज्ञैर्यजन्ति परमात्मविदो भवन्तं विष्णुस्वरूपमखिलेष्टिमयं विवस्वन्। ध्यायन्ति चापि यतयो नियतात्मचित्ताः सर्वेश्वरं परमात्मविमुक्तिकामा। नमस्ते देवरूपाय यज्ञरूपाय ते नमः। परब्रह्मस्वरूपाय चिन्त्यमानाय योगिभिः। उपसंहर तेजो यत्तेजसः संहतिस्तव। सृष्टेर्विधाताय विभो सृष्टौ चाहं समुद्यतः। मार्कण्डेय उवाच। इत्वेवं संस्तुतो भास्वान ब्राह्मण सर्गकर्तृणा। उपसंहृतवांस्तेजः परं स्वल्पमधारयत्। चकार च ततः सृष्टिं जगतः पद्मसंभवः। तथा तेषु महाभागः पूर्वकल्पान्तरेषु वै। देवासुरादीन् मर्त्याञ्च पश्वादीन् वृक्षवीरुधः। ससर्च पूर्ववद्ब्रह्म नरकाञ्च महामुने। इति श्रीमार्कण्डेयपुराणे षष्ठवतितमोऽध्याये आदित्यस्तवम्। नमो मित्रस्य वरुणस्य चक्षसे महो देवाय तदृतं सपर्यत। दूरे दृशे देवजाताय केतवे दिवस्पुत्राय सूर्याय शंसता। सा मा सत्योक्तिः परिपातु विश्वतो द्यावा च यत्र ततनन्नः नि च। विश्वमन्यन्निविशते यजेजति विश्वाहापो विश्वाहो देति सूर्यः। न ते अदेवः प्रदिवो निवासते यदेतशेभिः पतरैरधर्यसि। प्राचीनमन्यदनुवर्तते रज उदन्येन ज्योतिषा यासि सूर्या। येन सूर्यज्योतिषा बाधसे तमो जगच्च विश्वमुदयर्षि भानुना। तेनास्मद्विश्वमनिरामनाहुतिमपामीवामपदुष्मप्यं सुवा। विश्वस्य हि प्रेषितो रक्षसि व्रतमहे लयन्नुच्चरसि स्वधां अनु। यदद्यत्वा सूर्योपब्रवामहे तन्नो देवा अनुमंसीरतक्रतुम्। तन्नो द्यावा पृथिवी तन्न आप इन्द्र शृण्वन्तु मरुतो हवं वचः। माशूने भूमसूर्यस्य सन्दृशि भद्रं जीवन्तो जरनामशीमहि। विश्वाहा त्वा सुमनसः सुचक्षसः प्रजावन्तो अनमीवा अनागसः। उद्यन्तं त्वा मित्रमहो दिवे दिवे ज्योग्जीवाः प्रतिपश्येम सूर्या। महि ज्योतिर्बिभ्रतं त्वा विचक्षण भास्वन्तं चक्षुषे चक्षुषे मयः। आरोहन्तं बृहतः पाजसस्परि वयं जीवाः प्रतिपश्येम सूर्या। यस्य ते विश्वा भुवनानि केतुना प्रचेरते नि च विशन्ते अक्तुभिः। अनागास्त्वेन हरिकेश सूर्याह्नानो वस्य सावस्य सोदिः। शन्नो भवचक्षसा शन्नो अह्नाशं भानुनाशं हिमाशं घृतेन। यथाशमध्वञ्चमसद्दुरो नेतत्सूर्यद्रविनन्धेहि चित्रम्। अस्माकं देवा उभयाय जन्मने शर्म यच्छतद्विपदे चतुष्पदे। अदत्पिबदूर्जयमानमाशितं तदस्मै संयोररपो दधातन। यद्वो देवाश्च कृमजिह्वया गुरुमनसो वा प्रयुती देवहेलनम्। अरावायो नो अभिदुच्छुनायते तस्मिन् तदेनो वसवो निधेतन। ॐ शान्तिः शान्तिः शान्तिः। शुभकर दिव्यप्रभाव अनवद्य संचार आदित्य देवा। दिनकरा शुभकर दिव्यप्रभाव अनवद्य संचार आदित्य देवा। ఉదయ కిరణాల శోభితాహేళి వందనంబుల సేతు అందుకో స్వామి. ఉషోదయ కిరణాల శోభితాహేళి వందనంబుల సేతు అందుకో స్వామి. సప్తాశ్వరథమున చరించువాడ సప్తాశ్వరథమున చరించువాడ దీప్తితో లోకాల దీవించు ప్రభువ దీప్తితో లోకాల దీవించు ప్రభువా. దినకర శుభకర దివ్య ప్రభావ అనవద్య సంచార ఆదిత్య దేవ. దినకర శుభకర దివ్య ప్రభావ అనవద్య సంచార ఆదిత్య దేవా. రవిమలదృక్కుల భవ్య ప్రకాశ సవినయంబుగనీదు సంస్తుతి జేతు. ప్రవిమలదృక్కుల భవ్య ప్రకాశ సవినయంబుగనీదు సంస్తుతి జేతు. ఉదయ ప్రభాకర సదమల హృదయ మధ్యాహ్న మార్తాండ మాణిక్య తేజ. ఉదయ ప్రభాకర సదమల హృదయ మధ్యాహ్న మార్తాండ మాణిక్య తేజ. సాయంత్ర భానుడ శైత్య కిరణుండ తోయంబులిడుదును హాయిగా నీకు. సాయంత్ర భానుడ శైత్య కిరణుండ తోయంబులిడుదును హాయిగా నీకు. దినకర శుభకర దివ్య ప్రభావ అనవద్య సంచార ఆదిత్య దేవ. దినకర శుభకర దివ్య ప్రభావ అనవద్య సంచార ఆదిత్య దేవ. అనవద్య సంచార ఆదిత్య దేవ. అనవద్య సంచార ఆదిత్య దేవ. ఓం ఆదిత్యాయ చ సోమాయ మంగళాయ బుధాయ చ గురుశుక్రశనిభ్యశ్చ రాహవే కేతవే నమః. రవిస్తోత్రం జపాకుసుమ సంకాశం కాశ్యపేయం మహాద్యుతిం తమోరిం సర్వపాపాఘ్నం ప్రణతోస్మి దివాకరం. చంద్రస్తోత్రం దధిశంఖతుషారాభం క్షీరోదార్ణవసంభవం నమామి శశినం సోమం शम्भोर्मकुटभूषणम्। कुजस्तोत्रम्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहम्। बुधस्तोत्रम्। प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम्। गुरुस्तोत्रम्। देवानां च ऋषीणां च गुरुं काञ्चनसन्निभं बुद्धिमन्तं त्रिलोकेशं तं नमामि बृहस्पतिम्। शुक्रस्तोत्रम्। हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। शनिस्तोत्रम्। नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्ताण्डसम्भूतं तं नमामि शनैश्चरम्। राहुस्तोत्रम्। अर्धकायं महावीरं चन्द्रादित्यविमर्दनं सिंहिकागर्भसम्भूतं तं राहुं प्रणमाम्यहम्। केतुस्तोत्रम्। फलासपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। आदित्याय च सोमाय मङ्गलाय बुधाय च गुरुशुक्रशनिभ्यश्च राहवे केतवे नमः। ग्रहणामादिरादित्यो लोकरक्षणकारकः विषमस्थानसम्भूता पीडां हरतु मे रविः। रोहिणी स्यः सुधामूर्तिः सुधागात्रः सुधासनः विषमस्थानसम्भूता पीडां हरतु मे विधुः। भूमिपुत्रो महातेजा जगतां भयकृत सदा वृष्टिकृत वृष्टिहर्ता च पीडां हरतु मे कुजः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः अनेकशिष्यसम्पूर्णः पीडा हरतु मे गुरुः। दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः। प्रभुस्ताराग्रहाणां च पीडां हरतु मे भृगुः। सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः। मन्दचारः प्रसन्नात्मा पीडां हरतु मे शनिः। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः। अतनुचोर्ध्वकेशश्च पीडां हरतु मे शिखी। अनेकरूपवर्णैश्च शतशोधसहस्रशः। उत्पातरूपो जगतां पीडां हरतु मे तमः। इति ब्रह्माण्डपुराणोक्तं नवग्रहपीडाहरस्तोत्रं सम्पूर्णम्। श्रीमित्राय नमः। श्रीरवये नमः। श्रीसूर्याय नमः। श्रीभानवे नमः। श्रीखगाय नमः। श्रीपूष्णे नमः। श्रीहिरण्यगर्भाय नमः। श्रीमरीचये नमः। श्रीआदित्याय नमः। श्रीसवित्रे नमः। श्री अर्काय नमः। श्री भास्कराय नमः। ॐ नमो वेङ्कटेशाय पुरुषाय महात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। भूतावासो गिरौ वास श्रीनिवासश्रीहपतिः अच्युतानन्तगोविन्दः पायाद्वेङ्कटनायकः। मुखे चारुहासं करे शङ्खचक्रौ ग्रळे रत्नमाला स्वयं मेघवर्णं कटौ दिव्यशस्त्रं प्रियं रक्तवस्त्रं धरन्तं मुरारिं भजे वेङ्कटेशं। शेषशैलशिरोरत्नं समस्तसुरसेवितम् आविर्भूतं शिवस्थाने कोटिकन्दर्पसुन्दरं लवलीदेवसेनाख्य श्रीभूसहचरं हरं सौभाग्यदायकं विष्णुं वेङ्कटेशं समर्चयः। श्रियः पतिं विभुं नित्यं सृष्टिस्थित्यन्तकारणं समस्तजगदाधारं श्रीनिवासं नमाम्यहम्। ॐ श्रीहक्कान्ताय कल्याणनिधये निधयेऽर्थिनां श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्। श्रीवैकुण्ठविरक्ताय स्वामि पुष्करिणितटे रमया रममाणाय वेङ्कटेशाय मङ्गलम्। ॐ वेङ्कटेशाय विद्महे श्रीमन्नाथाय धीमहि तन्नः श्रीसः प्रचोदयात्। नारायणं परब्रह्मा सर्वकारणकारकम् प्रपद्ये वेङ्कटेशाख्यां तदेव कवचं मम। सहस्रशीर्षा पुरुषो वेङ्कटेशशिरोवतु प्राणेश प्राणनिलयः प्राणं रक्षतु मे हरिः। आकाशराट्सुतानाथा आत्मानं मे सदावतु। देवदेवोत्तमः पायाद्देहं मे वेङ्कटेश्वरः। सर्वत्र सर्वकालेषु मङ्गाम्बाजानिरीश्वरः। पालयेन्मामकं कर्मसाफल्यं नः प्रयच्छतु। ययेतद्वज्रकवचमभेद्यं वेङ्कटेश्वरः सायं प्रातः पठेन्नित्यं मृत्युं तरति निर्भयः। श्रीवेङ्कटेश्वरकवचस्तोत्रं सम्पूर्णम्। तेजसामसि तेजस्वी त्रयीमूर्तिदिवाकरः पद्मबन्धुः सह प्रांसुः आदित्यः शरणं मम। ग्रहणामादिरादित्यो लोकरक्षणकारकः विषमस्थानसम्भूता पीडां हरतु मे रविः।